ఓం స్వామి శరణమయ్యప్ప అయ్యప్ప స్వామి యొక్క ఈ స్తోత్రాన్ని పఠించడం వల్ల ధైర్యాన్ని శక్తిని ఇస్తుంది మరియు కష్టాలను దూరం చేస్తుంది అయ్యప్ప స్వామి యొక్క స్తోత్రాన్ని విన్నా స్వామి మనల్ని దుష్ట శక్తుల నుండి శత్రువుల నుండి రక్షణ కవచంలో ఉండి రక్షిస్తారు అంతేకాక మనకు మనశ్శాంతి ఆరోగ్యం కూడా లభిస్తాయి 又该。<洛> <music> क्षिप्रसादं निरतम् शास्तारं प्रणमाम्यहम् ॐ शास्तारं प्रणमाम्यहम् ॐ स्वामी शरणमय्यप्पा अस्मत्कुलेश्वरं देवम् अस्मतौ शत्रुविनाशनम् अस्मदिष्टा प्रदातारं शास्तारं प्रणमाम्यहम् ओ, स्वाम्ये शरणमय्यप्पा पाण्डेशवं सतिलकं भारते केलिविग्रहम् आर्तत्राणपरं देवम् शास्तारं प्रणमाम्यहम् ॐ स्वाम्ये रत्नाक्यमेतद्यो नित्यं शुद्धः पटे नरः तस्य प्रसन्नो भगवान् शास्तावसति मानसे ॐ स्वाम्ये शरणमय्यप्पा त्र्यम्बकापुराधीशम् गणाधिपसम गजारूढामहं वन्दे शास्तारङ्कुलदैवतम् ॐ स्वामये शरणमय्यप्पा यस्य दन्म महावैद्यं दयानिधिम् ओ स्वामी शरणमय्यप्पा अरुणोदयसङ्काशम् नीलकुण्डलधारणम् नीलाम्बरधरं देवं वन्देहं ब्रह्मनन्दनम् ओ स्वाम्ये शरणमय्यप्पा चापबाणं वामस्ते चिन्मुद्रम् दक्षिणाकरे विलसत्कुण्डलधरम् वन्देहम् कर्णमाला विभूषणम् सुवीराट्टधरम् देवम् वन्देहं शम्बुनन्दनम् वन्देहं पाण्ड्यनन्दनम् ॐ स्वामी शरणमय्यप्पा भूतबेतालसंसेव्यम् काञ्च नात्रीनिवासितम् मणिकण्ठामितिख्यातम् वन्देहं शक्तिनन्दनम् ॐ स्वामी शरणमय्यप्पा श्रीहरीशपुत्रं देवं श्रीहरीशङ्करात्मजं शबरीगिरीश्वरं शे देवं नमामि भूतनायकम् जगत्प्रियं जगन्नाथं जगदानन्ददायकम् जगदीशं कृपापूर्णं पूर्णं नमामि गिरिजात्मजम् परमेशात्मजं देवं नमामि पापनाशनम् ओ स्वामी शरणमय्यप्पा जनार्दनसुतं देवं वासवेशं नमामि जगदीश्वरम् ॐ स्वामी पालनेत्रसुतं देवं कलिदोषनिवारणं बालरूपं लोकनाथं नमामि शबरीश्वरम् ॐ स्वामी शरणमय्यप्पा ॐ श्रीभूतनाथसदानन्दा सर्वभूतदया रक्ष रक्ष शास्त्रे तुभ्यं नमो नमः